विश्वविजय सरस्वती कवचम्। ब्रह्मोवाच शृणु वत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वै रासमण्डले अतीव गोपनीयं च कल्पवृक्षसमं परम्। अश्रुदात् भूतमन्त्राणां समूहैश्च समन्वितं यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमांश्च बृहस्पति पठनाद्धारणाद्वाग्मी कवीन्द्रो वाल्मीको मुनिः। स्वायंभुवो मनुश्चैव यद्धृत्वा सर्वपूजितः कणादो गौतमः कण्वः पाणिनि शाकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनाद्ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तिको देवलस्तथा जैघोषभ्योत जापालिर्यत् धृत्वा सर्वपूजिताः कवचस्यास्य विप्रेन्द्र ऋषिरेव प्रजापतिः स्वयं च बृहतिश्छन्दो देवता शारदाम्बिका। सर्वतत्त्वपरिज्ञाने सर्वार्थसाधनेषु च कवितासु च सर्वासु विनियोगः प्रकीर्तितः। श्रीं ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः। श्रीं वाग्देवतायै स्वाहा भालं मे सर्वतावतु। ॐ सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम्। ॐ श्रीं ह्रीं भगवत्यै स्वाहा नेत्रयुग्मं सदावतु। ऐं ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वतोऽवतु। ॐ ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा ओष्ठं सदावतु। ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिः सदावतु। ऐमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीं सदावतु। ॐ श्रीं विद्याधिष्ठातृदेव्यै स्वाहा वक्षः सदावतु। ॐ ह्रीं विद्यास्वरूपायै स्वाहा मे पातु नाभिकाम्। ॐ ह्रीं ह्रीं वाण्यै स्वाहेति मम हस्तौ सदावतु। ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु। ॐ वाग्धिष्ठातृदेव्यै सर्वसदावतु। ॐ सर्वकण्ठवासिन्यै स्वाहा प्राच्यां सदावतु। ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु। ॐ ऐं ह्रीं श्रीं क्लीं सरस्वत्यै बुधजनन्यै स्वाहा। सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु। ऐं ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्यां मे सदावतु। कविजिह्वाग्रवासिन्यै स्वाहा मां वारुणेवतु। ॐ सर्वाम्बिकायै स्वाहा वायव्ये मां सदावतु। ॐ ऐं श्रीं गद्यपद्यवासिन्यै स्वाहा मामुत्तरेवतु। ऐं सर्वशास्त्रवासिन्यै स्वाहैशान्यां सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्ध्वं सदावतु। ऐं ह्रीं पुस्तकवासिन्यै स्वाहादो मां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा मां सर्वतोऽवतु। इति ते कथितं विप्र ब्रह्ममन्त्रौ गाविग्रहम्। इदं विश्वजयं नाम कवचं ब्रह्मरूपकं पुरा श्रुतं धर्म वक्तात् पर्वते गन्धमादने। तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्थ्य विधिवत् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवत् भूमौ कवचं धारयेत् सुधीः। पञ्चलक्षजपैनैव सिद्धं तु कवचं भवेत्। यदि स्यात् सिद्धकवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत्। शक्नोति सर्वे जेतुं स कवचस्य प्रसादतः। इति सम्पूर्णम्।